జై గురుదత్త టీచర్. నా పేరు కిరీటి, మా అమ్మ పేరు కృష్ణవేణి, మా నాన్న పేరు రామకృష్ణ, మా టీచర్ పేరు మల్లీశ్వరి టీచర్. ఈ రోజు నేను 6th చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్ భగవద్గీత అథ షష్ఠోధ్యాయః ఆత్మ సంయమ యోగః. श्री भगवानुवाच अनाश्रितः कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी स योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् बंधुः आत्मैव रिपुरात्मनः बन्धुरात्मा या येनात्मैहात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समचितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्त्वात्मा कूटस्थोऽपि जितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं स्थितः एकाकीयत चित्तात्मा निराशीर परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः युत्स्थितं नातिनीचं शैलाजिनकुशोत्तरम् तत्र एकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य आसिताग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्त्रियो गोष्ठी न चैकान्तमनस्नतः स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नस्य योगो भवति दुःखः चित्तम् आत्मन्येव सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यच्चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवा यत्र पश्यन्न तुष्यति सुखमत्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति अत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थिते
युक्तः योगो निर्विण्ण चेतसा त्यक्त्वा सर्वं विनियम्य समं ततः शनैः शनैरुपरमेत् बुद्ध्याधृतिगृहीतया आत्मसंस्थन्मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततः ततो नियम्यैतत् आत्मन्य योगिनं सुखमुत्तमम् उपशान्तरजसं ब्रह्मभूतं युञ्जन्नेवं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतानि च आत्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगोऽस्त्वया प्रोक्तः साम्येन मधुसूदन चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाति बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन कौन्तेय वैराग्येन दृश्यते अध्यात्मना तु यतता शक्यो वाक्तुमुपायतः अर्जुन उवाच श्रद्धयोपेतः योगाच्छलितमानसाः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयभ्रष्टः छिन्नाद्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणि योनिः भूता विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् स्थित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते कुले भवति धीमताम् लोके संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन यतेनोऽपिशः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽधिमतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भव अर्जुन योगिनामपि सर्वेषां मद्गतेन यो मां तमेव ॐ तत्सदिति श्रीमद्
జయ గురుదత్త కిరీటి, నాకు 3, 4, 5 ఈ 3 శ్లోకాలు వినిపించలేదు. ఇంకొకసారి చెప్పు. 6 వృక్షోర్ మునేర్ యోగం. మునేర్ అనాలి, నే అనాలి ఇక్కడ. చెప్పు. 6 వృక్షోర్ మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే యదా హినేంద్రియార్థేషు న కర్మత్వనుసజ్జతే నాహి యోగారూఢస్తదోచ్యతే ఆత్మ ఆత్మైవరి పురాత్మనః. 33వ శ్లోక. యోయం యోగస్త్వయా, అది చెప్పు ఒకసారి. యోగస్త్వయా ఏం చెప్తున్నావు ఇక్కడ? ఇంకొకసారి చెప్పు. యోయం ఫస్ట్ పాదమే వినిపించలేదు. ఇంకొకటి ఏంటి, 41 శ్లోకాలో ఉషిత్వా అని చెప్పాలి. ఉషీకి దీర్ఘం, గుడి దీర్ఘం పెడుతున్నావు. ఉషిత్వా శాశ్వతి సమాహ ప్రాప్య పుణ్యకృతాం లోకాన్. ఉషిత్వా ఉషీత్వా అంటున్నావు, ఉషీకి గుడి దీర్ఘం పెడుతున్నావు. అదొకటి కరెక్షన్ ఉంది అంతే. ఇంకా బాగా చెప్పావు కిరీటి. జయ గురుదత్త.